बोल गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते सप्तम स्कंधे अथ पंचदशो अध्याय। श्री नारद उवाच। कर्मनिष्ठा द्विजाः केचित् तपोनिष्ठा नृपा परे स्वाध्याये अन्ये प्रवचने ये केचित् ज्ञानी योगयोः ज्ञाननिष्ठाय देयानि कव्यान्यानन्त्यमिच्छता दैवे च तद्भावे स्याद् इतरेभ्यो यथार्हतः। द्वौ देवे पितृकार्ये त्रीनैकमुभ्यत्र वा भोजयेत् सुसमृद्धोऽपि श्राद्धे कुर्यान्न विस्तरं देशकालोचितश्रद्धा द्रव्यपात्रार्हणानि च सम्यग् भवन्ति नैतानि विस्तरात् स्वजनार्पणात् देशे काले च सम्प्राप्ते मुनयन्नं हरिदैवतं श्रद्धया विधिवत् पात्रे न्यस्तं कामधुक्षयं देवर्षि पितृभूतेभ्यः आत्मने स्वजनाय च अन्नं संविभजन् पश्येत् सर्वं तत्पुरुषात्मकं न दद्यादामि संश्राद्धे न चाद्याद् धर्मतत्त्ववित् मुनयन्नैः स्यात् परा प्रीतिर्यथा न पशुहिंसया नैतादृशः परो धर्मो नृणां सद्धर्मिच्छतां न्यासो दण्डस्य भूतेषु मनोवाक्कायजस्य यः एके कर्ममयान् यज्ञान् ज्ञानिनो यज्ञवित्तमाः आत्मसंयमनेनिहा जुह्वति ज्ञानदीपिते द्रव्ययज्ञैर्यक्षमाणं दृष्ट्वा भूतानि बिभ्यति एषमा करुणो हन्यात् तजज्ञो ह्यसुत्रवध्रुवं तस्माद्दैवोपपन्नेन मुनयन्नेनापि धर्मवित् सन्तुष्टो रहाः कुर्यान् नित्यनैमित्तिकी क्रियाः विधर्मः परधर्मश्च आभास उपमा छलः अधर्मशाखाः पञ्चेमा धर्मज्ञो धर्मवत् त्यजेत् धर्मबाधो विधर्मः स्यात् परधर्मोऽन्यचोदितः उपधर्मस्तु पाखण्डो दम्भो वा शब्दभिच्छलः यस्त्विच्छया कृतः पुंभिराभासो ह्याश्रमात् पृथक् स्वभावविहितो धर्मः कस्य निष्ठः प्रशान्तये धर्मार्थमपि नेहेत् यत्रार्थं बाधनो धनम् अनिहानिह मानस्य महाहेर्विवृत्तिदा सन्तुष्टस्य निरीहस्य स्वात्मा रामस्य यत् सुखं कुतस्तत् कामलोभेन धावतोऽर्थे हयादिशः सदा सन्तुष्टमनसः सर्वाः सुखमया दिशः शर्कराकण्टकादिभ्यो यथोपानत्पदः शिवं सन्तुष्टः केन वा राजन् न वर्तेतापि वारिणा औपस्थ्यजैहव्यकार्पण्याद् गृहपालायते जनः असन्तुष्टस्य विप्रस्य तेजो विद्या तपो यशः श्रवन्तीन्द्रियालौल्येन ज्ञानं चैवावकीर्यते कामस्यान्तं च क्षुद्रद्भ्यां क्रोधस्यैतत्फलोदयात् जनो याति न लोभस्य जित्वा भुक्त्वा दिशो भुवः
पंडिता बहवो राजन् बहुज्ञाः संशयच्छिदः सदशस्पतयोऽप्येके असन्तोषात् पतन्यधः असङ्कल्पाज्जयेत् कामं क्रोधं कामविवर्जनात् अर्थानर्थेच्छया लोभं भयं तत्त्वावमर्शनात् आन्वीक्षिज्ञासुकुमोहौ दम्भं महदुपाश्रया योगान्तरायान्मौनेन हिंसां कायाद्यनिहया कृपया भूतजं दुःखं दैवं जह्यात् समाधिना आत्मजं योगवीर्येण निद्रां सत्त्वनिषेवया रजस्तमश्च सत्त्वेन सत्त्वं चोपशमेन च एतत् सर्वं गुरौ भक्त्या पुरुषो ह्यञ्जसाजयेत् यस्य साक्षात् भगवती ज्ञानदीपप्रदे गुरो मर्त्या सद्धिः श्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानपुरुषेश्वरः योगेश्वरैर्विमृग्याङ्घ्रि लोकोऽयं मन्यते नरम् षड्वर्गसंयमैकान्ताः सर्वा नियमचोदनाः तदन्ता यदि नो योगान् आवहेयुः श्रमावहाः यथा वार्तादयो ह्यर्था योगस्यार्थं न बिभ्रति अनर्थाय भवेयुस्ते पूर्तमिष्टं तथा शतः यश्चित्तविजयेत्तः स्यान्निःसङ्गो परिग्रहः एको विविक्तशरणो भिक्षुर्भिक्षामितासनः देशे शुचौ समे राजन् संस्थाप्यासनमात्मनः स्थिरं समं सुखं तस्मिन्नासीत् तर्ज्वङ्ग ओमिति प्राणापानौ सन्निरुध्यात् पूर्वकुम्भकरेचकैः यावन्मनस्त्यजेत् कामान् स्वनाशाग्रनिरीक्षणः यतो यतो निःसरति मनः कामहतं भ्रमत् ततस्तत उपाहृत्य हृदि रुन्ध्याच्छनैर्बुधः एवमभ्यसतश्चित्तं कालेनाल्पीयसायतेः अनिशं तस्य निर्वाणं यात्यनिन्धनवह्निवत् कामादिभिर्नाविद्धं प्रशान्ताखिलवृत्ति यत् चित्तं ब्रह्मसुखं स्पृष्टं नैवोत्तिष्ठेत् कर्हिचित् यः प्रव्रज्य गृहात् पूर्वं त्रिवर्गावपनात् पुनः यदि सेवेत तान् भिक्षुः स वैवान्ताश्रयपत्रपः यैः स्वदेहः स्मृतो नात्मा मर्त्यो विक्रमे भस्मसात् त एनमात्मसात् कृत्वा श्लाघयन्ति ह्यसत्तमाः गृहस्थस्य क्रियात्यागो व्रतत्यागो वटोरपि तपस्विनो ग्रामसेवा भिक्षुरिन्द्रियलोलता आश्रमापसदाह्येते खल्वाश्रम विडम्बकाः देवमाया विभूणास्तान् उपेक्षेतानुकम्पया आत्मानं चेद् विजानीयात् परं ज्ञानधुताशयः किमिच्छन् कस्य वा हेतोर्देहं पुष्णाति लम्पटः आहुः शरीरं रथमिन्द्रियाणि हयानभीषून्मन इन्द्रियेशं वर्तमानि मात्राधिष्णां च सूतं सत्त्वं बृहद्बन्धुर्मीश सृष्टम् अक्षं दशप्राणम् अधर्मधर्मौ चक्रेऽभिमानं रथिनं च जीवं धनुर्हि तस्य प्रणवं पठन्ति शरं तु जीवं परमेव लक्ष्यं रागो द्वेष
हर्षश्च लोभश्च शोकमोहौ भयं मदः मानोऽवमानोऽसूया च माया हिंसा च मत्सरः रजः प्रमादः क्षुन्निद्रा शस्त्रवस्त्वेव मादयः रजस्तमः प्रकृतयः सत्त्वप्रकृतयः क्वचित् यावन्नृकाय रथम् आत्मवशोपकल्पं दत्ते गरिष्ठचरणार्चनया निशातं ज्ञानासिमच्युतबलो दधदस्तशत्रुः स्वराज्यस्तुष्ट उपशान्त इदं विजह्यात् न चेत् प्रमत्तं सदिन्द्रियवाजिषूता नीत्वोत्पथं विशदस्युषु निक्षिपन्ति ते दस्यवः सह्य सूतममुं तमोन्धे संसारकूप उरुमृत्युभये क्षिपन्ति प्रवृत्तिं च निवृत्तं च द्विविधं कर्म वैदिकम् आवर्तेत प्रवृत्तेन निवृत्तेनाश्नुते मृतं हिंस्रं द्रव्यमयं काम्यम् अग्निहोत्राद्यशान्तिदं दर्शश्च पूर्णमासश्च चातुर्मास्यं पशुः श्रुतः एतदिष्टं प्रवृत्ताख्यं हुतं प्रहुतमेव च पूर्तं सुरालया रामकूपाजीव्याधिलक्षणम् द्रव्यसूक्ष्मविपाकश्च धूमो रात्रिर्पक्षयः अयनं दक्षिणं सोमो दर्श औषधिविरुधः अन्नं रेत इति क्षमेषु पितृयानं पुनर्भवः एकैकस्येनानुपूर्वं भूत्वा भूत्वेह जायते निषेकादिशंसानान्तैः संस्कारैः संस्कृतो द्विजः इन्द्रियेषु क्रियायज्ञान् ज्ञानदीपेषु जुह्वति इन्द्रियाणि मनस्युर्मो वाचि वैकारिकं मनः वाचं वर्णसमाम्नाये तमोङ्कारेश्वरे न्यसेत् ओङ्कारं बिन्दौ नादे तं तु प्राणे महत्यमुम् अग्निः सूर्यो दिवा प्राणा शुक्लो राकोत्तरं स्वराट् विश्वश्च तैजसः प्राज्ञस्तुर्य आत्मा समन्वयात् देवयानमिदं प्राहुर्भूत्वा भूत्वानुपूर्वशः आत्मा याज्युपशान्तात्मा यात्मस्थो न निवर्तते य एते पितृदेवानां यने वेद निर्मिते शास्त्रेण चक्षुषा वेद जनस्थोऽपि न मुह्यति आदावन्ते जनानां सद् बहिरन्तः परावरं ज्ञानं ज्ञेयं वचो वाच्यं तमो ज्योतिस्त्वयं स्वयम् आबाधितोऽपि ह्याभासो यथा वस्तुतयः स्मृता दुर्घटत्वादेन्द्रियकं तद्वदर्थविकल्पितं चित्यादीनामिहार्थानां छाया न कतमापि न संघातो विकारोऽपि न पृथङ्नान्वितो मृषा धातवो वै वित्वाच्च तन्मात्रा वयवैर्विना नस्युर्ह्यसत्यव वयविन्यसन्नव नस्युर्हसत्यव यविन्यसन्नव यवोऽन्ततः स्यात् सादृश्यभ्रमस्तावत् विकल्पे सति वस्तुनः जाग्रत्स्वापौ यथा स्वप्ने तथा विधिनिषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनः वर्तयन् स्वानुभूतेः त्रीन् स्वप्नान्धुनुते मुनिः कार्यकारणवस्त्वैक्यमर्शनं पटतन्तुवत् अवस्तुत्वात् विकल्पस्य भावाद्वैतं
तदुच्यते यद् ब्रह्मणि परे साक्षात् सर्वकर्मसमर्पणं मनोवाक्तनुभिः पार्थ क्रियाद्वैतं तदुच्यते आत्मजाया सुतादीनाम् अन्येषां सर्वदेहिनां यत् स्वार्थकामयोरैक्यं द्रव्याद्वैतं तदुच्यते यद् यस्य वा निषिद्धं स्यात् येन यत्र यतो नृप सतेनेहेत कर्माणि नरो नान्यैर्नापदे एतैरन्यैश्च वेदोक्तैर्वर्तमानः स्वकर्मभिः ग्रहेभ्यस्य गतिं यायात् राजंस्तद्भक्तिवाङ् नरः यथा हि योऽयं नृपदेव दुस्त्यजा दापद्गणादुत्तरतात्मनः प्रभो यत्पादपङ्केरुहसेवया भवा नहासीन्निर्जितदिग्गजः क्रतून् अहं पुरा भवं कश्चिद् गन्धर्व उपवर्हणः नाम्नातीते महाकल्पे गन्धर्वाणां सुसम्मतः रूपे पेशलमाधुर्ये सौगन्ध्या प्रियदर्शनः स्त्रीणां प्रियतमो नित्यं मत्तस्तु पुरुलम्पटः एकदा देवसत्रे तु गन्धर्वाप्सरसां गणाः उपहूता विश्वसृगभिर्हरिगाथोपगायने अहं चागायंस्तद् विद्वान् स्त्रीभिः परिवृतो गतः ज्ञात्वा विश्वसृजस्तन्मे हेलनं से पुरोजसा या हि त्वं शूद्रतामाशु नष्टश्रीः कृतहेलनः तावद्दास्यामहं यज्ञे तत्रापि ब्रह्मवादिनां शुश्रूषयानुसंगेन प्राप्तोऽहं ब्रह्मपुत्रतां धर्मस्ते गृहमेधियो वर्णितः पापनाशनः गृहस्थो येन पदवीम् अंजसा न्यासिनामियात् यूयं नृलोके बत्भूरिभागा लोकं पुनाना मुनयोऽभियन्ति येषां ग्रहाणावसतीति साक्षाद् गूढं परं ब्रह्म मनुष्यलिङ्गं स वा अयं ब्रह्म महद्विमृग्यं कैवल्यनिर्वाणसुखानुभूतिः प्रियः सुहृदवः खलु मातुलेये आत्मार्हणीयो विधिकृद्गुरुश्च न यस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष ससात्वतां पतिः। श्री शुक उवाच इति देवर्षिणा प्रोक्तं निशम्य भरतर्षभः पूजयामास सुप्रीतः कृष्णं च प्रेम विह्वलः कृष्णपार्थावुपामन्त्रे पूजितः प्रययौ मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थः परं विस्मितः इति दाक्षायणीनां ते पृथक्वंशाः प्रकीर्तिताः देवासुरमनुष्याद्या लोका यत्र चराचराः। इति श्रीमद्भागवते महापुराणे 82 अष्टादशसाहस्र्यां पारमहंस्यां संहितायां सप्तम स्कन्धे प्रहलादानुचरिते युधिष्ठिर नारद संवादे सदाचार निर्णयो नाम 15 अध्यायः। इति सप्तमः स्कन्धः समाप्तः। हरि ओम तत्सत्। तीसरे दिन की कथा आज पूरी हो चुकी है, कल से होगी चौथे दिन की कथा। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पयेत्।